श्रीगणेशाय नमः। अथ श्रीगणेश रक्षा स्तोत्रम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। मोदाकरात्त मोदकम् सदा विमुक्तिसाधकम्। कलाधरावतंसकम् विलासिलोकरक्षकम्। अनायकैकनायकम् विनाशिते भदैत्यकम्। नताशुभाशुनाशकम् नमामि तं विनायकम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। न ते तरातिभीकरम् नवोदितार्कभास्वरम्। न मत्सुरारिनिर्जरम् न ताधिकापदुद्धरम्। सुरेश्वरम् निधीश्वरम् गजेश्वरम् गणेश्वरम्। महेश्वरम् तमाश्रये परात्परम् निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। समस्तलोकशङ्करम् निरस्तदैत्यकुञ्जरम्। दरेतरोदरम् वरम् वरेभवक्त्रमक्षरम्। कृपाकरम् क्षमाकरम् मुदाकरम् यशस्करम्। मनस्करम् नमस्कृताम् नमस्करोमि भास्वरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। अकिञ्चनार्तिमार्जनम् चिरन्तनोक्तिभाजनम्। पुरारिपूर्वनन्दनम् सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणम् धनञ्जयादिभूषणम्। कपोलदानवारणम् भजे पुराणवारणम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम्। अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरम् वसन्तमेव योगिनाम्। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम्। प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगताम् अदोषताम् सुशाहितीम् सुपुत्रताम्। समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। श्रीगणपति देवार्पणमस्तु। जय गणेश जय गणेश जय गणेश पाहि माम्।
जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश रक्ष माम् मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् न ते तरातिभीकरं न वोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् श्री गणपति देवार्पणमस्तु जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम्
जय गणेश जय गणेश जय गणेश रक्ष माम्। मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। न ते तरातिभीकरं न वोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। श्री गणपति देवार्पणमस्तु। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम्
अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् न ते तरातिभीकरं न वोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् श्री गणपति देवार्पणमस्तु जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश रक्ष माम् मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश जय गणेश जय गणेश पाहि माम्
जय गणेश जय गणेश जय गणेश रक्ष माम्। न ते तराति भीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश रक्ष माम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश रक्ष माम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम्। जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश रक्ष माम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनाम्। तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश रक्ष माम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगताम् अदोषताम् सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। जय गणेश पाहि माम्। जय गणेश गणेश रक्ष माम्। श्रीगणपति देवार्पणमस्तु। जय गणेश पाहि माम्। जय गणेश रक्ष माम्। जय गणेश पाहि माम्। जय गणेश रक्ष माम्। जय गणेश रक्ष माम्। मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम्। अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम्। जय गणेश पाहि माम्। जय गणेश रक्ष माम्। न ते तराति भीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम्।
सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातगे हृदि स्मरन् गणेश्वरम्। अरोगताम् अदोषताम् सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। श्रीगणपति देवार्पणमस्तु। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। न ते तराति भीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि माम्।
जय गणेश जय गणेश जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करं नमस्कृतं नमस्करोमि भास्वरम् जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश पाहि माम् जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश पाहि माम् जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषताम् सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश पाहि माम् जय गणेश रक्ष माम् श्रीगणपति देवार्पणमस्तु जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश पाहि माम् जय गणेश रक्ष माम् जय गणेश रक्ष माम् मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश पाहि माम् जय गणेश रक्ष माम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरम् महेश्वरं तमाश्रये परात्परं निरन्तरम् जय गणेश पाहि माम् जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम्
कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। श्रीगणपति देवार्पणमस्तु। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। मोदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। जय गणेश जय गणेश जय गणेश पाहि माम्। जय गणेश जय गणेश जय गणेश रक्ष माम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। जय गणेश जय गणेश जय गणेश पाहि माम्।
जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् श्रीगणपति देवार्पणमस्तु जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश रक्ष माम् मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्
प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषतां सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् श्रीगणपति देवार्पणमस्तु जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् जय गणेश जय गणेश जय गणेश रक्ष माम् मोदाकरात्तमोदकं सदा विमुक्तिसाधकम् कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकम् नताशुभाशुनाशकं नमामि तं विनायकम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् न ते तरातिभीकरं नवोदितार्कभास्वरम् न मत्सुरारिनिर्जरं न ताधिकापदुद्धरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेतरोदरं वरं वरेभवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करम् मनस्करं नमस्कृतां नमस्करोमि भास्वरम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् जय गणेश जय गणेश जय गणेश पाहि माम्
जय गणेश जय गणेश जय गणेश रक्ष माम् नितान्तकान्त दन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनाम् तमेकदन्तमेव तं विचिन्तयामि सन्ततम् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातगे हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषताम् सुशाहितीं सुपुत्रताम् समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि माम् जय गणेश जय गणेश जय गणेश रक्ष माम् श्रीगणपति देवार्पणमस्तु।